हिंदू स्वयं सेवक संघ प्रार्थना। सर्वमंगलमांगल्यां देवीं सर्वार्थसाधिकां शरण्यां सर्वभूतानां नमामो भूमिमातरम्। सच्चिदानन्दरूपाय विश्वमंगलहेतवे विश्वधर्मैकमूलाय नमोऽस्तु परमात्मने। विश्वधर्मविकासार्थं प्रभो संघटिता वयं शुभामाशिषमस्मभ्यं देहि तत्परिपूर्तये। अजय्यम् आत्मसामर्थ्यं सुशीलं लोकपूजितं ज्ञानं च देहि विश्वेश ध्येयमार्गप्रकाशकम्। समुत्कर्षोऽस्तु नो नित्यं निःश्रेयससमन्वित तत्साधकं स्फुरत्वन्तः सुवीरव्रतमुज्ज्वलम्। विश्वधर्मप्रकाशेन विश्वशान्तिप्रवर्तके हिन्दुसङ्घटनाकार्ये ध्येयनिष्ठा स्थिरास्तु नः। सङ्घशक्तिर्विजेत्रियं कृत्वा स्मद्धर्मरक्षणं परमं वैभवं प्राप्तुं समर्थास्तु तवाशिषा। त्वदीये पुण्यकार्येऽस्मिन् विश्वकल्याणसाधके त्यागसेवाव्रतस्यायं कायो मे पततु प्रभो। विश्वधर्म की जय।